नवग्रहपीडाहरस्तोत्रमु ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुदासनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमपुत्रो महातेजा जगतां भयकृत्तदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडा हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णं पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदच्च महामतिः दैत्यमन्त्री गुरुस्तेषां प्राणदच्च महामतिः प्रपुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदंष्टो महाबलः अतनुश्चोत्रकेशश्च पीडां हरतु मे शिखी अनेकरूपवर्णैश्च शतशोधासहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः इति नवग्रहपीडनाहरस्तोत्रं सम्पूर्णं स्वस्ति नवग्रहपीडाहरस्तोत्रमु ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणी सह सुधामूर्तिः सुधागात्रः सुदासनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमपुत्रो महातेजा जगतां भयकृत्तदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडा हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णं पीडां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदच्च महामतिः दैत्यमन्त्री गुरुस्तेषां प्राणदच्च महामतिः प्रपुस्ताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदंष्टो महाबलः अतनुश्चोत्रकेशश्च पीडां हरतु मे शिखी अनेकरूपवर्णैश्च शतशोधासहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः इति नवग्रहपीडनाहरस्तोत्रं सम्पूर्णं स्वस्ति।